श्री नृसिंहकवचं प्रहल्लादकृतं। नृसिंहकवचं वक्ते प्रहल्लादेनोदितं पुरा। सर्वरक्षकरं पुण्य सर्वोपद्रवनाशनं सर्वसम्पत्करं चैव स्वर्गमोक्षप्रदायकं। ध्यात्वा नृसिंहं देवेशं हेमसिंहासनस्थितं विवृतास्य त्रिनयनं शरदिन्दुसमप्रभं लक्ष्यालिङ्गितवामाघं विभूतविरूपाश्रितं चतुर्भुजं कोमलाङ्गं स्वर्णकुण्डलशोभितं सरोजशोभितोरस्क रत्नकेयूरमुद्रितं तप्तकाञ्चनसङ्काशं पीतनिर्मलवाससम् इन्द्रादिसुरमौळिस्फुर माणिक्यदीप्तिभिं विराजितपदद्वन्द्व शङ्खचक्रादिहेतिभिं गरुदात्मा सविनयं स्तूर्यमानं मुदान्वितं स्वहृत्कमलसंवासं कृत्वा तु कवचं पठेत्। नृसिंहो मे शिरं पातु लोकरक्षात्मकसम्भवम् सर्वगोपिस्तम्भवासं पालं मे रक्षतु ध्वनिः। नृसिंहो मे दृश्यौ पातु सोमसूर्याग्निलोचनम् स्मृति मे पातु नृहरिमुनिवर्यस्तुतिप्रियः नासं मे सिंहनासस्तु मुखं लक्ष्मीमुखप्रियः सर्वविद्यादिपयं पातु नृसिंहो रसानां ममः वक्तं पाद्विदुद्वदनं सदा प्रहल्लादवन्दितं नृसिंह पातु मे कण्ठं स्कन्धो भूभरणान्तकृत् दिव्यास्तशोभितो भुजो नृसिंहो पातु मे भुजौ करौ मे देववरदो नृसिंह पातु सर्वतः हृदयं योगिसाध्यश्च निवासं पातु मे हरिं मध्यं पातु हिरण्याक्षवक्षकुक्षिविधारणः नाभिं मे पातु नृहरि स्वनाभिब्रह्म संस्तुतः ब्रह्माण्डकोटयं कट्या यस्यास्वौ पातु मे कटिं गुह्यं मे पातु गुह्यानां मन्त्राणां गुह्यरूपधृक् ऊरु मनोभयं पातु जानुनीनररूपधृक् सङ्घे पातु धराभारहर्ता योऽस्वो नृस्केसरी सुराराज्यप्रदा पातु पादौ मे नृहरीश्वरः सहस्रशीर्षा पुरुष पातु मे सर्वशस्त्रानुमम् महोग्रपूर्वतं पातु महावीराग्रजोग्निथ महाविष्णुदक्षिणे तु महाज्वालस्तनैऋत्यो पश्चिमे पातु सर्वेषु दिश मे सर्वतोमुखः नृसिंह पातु वायुव्या सौम्यं भूषणविग्रह ईशानं पातु भद्रो मे सर्वमङ्गलदायकम् संसारभयदं पातु मृत्यो नृकेसरी
इदं नृसिंहकवचं प्रह्लादमुखमण्डितं भक्तिमान् यां पठेन्नित्यं सर्वपाप्यै प्रमुच्यते पुत्रवान् धनवान् लोके दीर्घायुरप्रजाप्यते यं यं कामयते कामम् तं तं प्राप्नोत संशयम् सर्वत्र जयामहाप्नोति सर्वत्र विजयी भवेत् भूम्यन्तरिक्षदिव्यानां गृहाणां विनिवारणम् वृश्चिकोरगतसम्भूत विशापहरणं परम् ब्रह्मराक्षसयक्षाणां दूरोत्सावरणकारणम् भूर्जे वाताळपत्रेभ कवचं लिखितं शुभम् करमूले धृतं येन सिद्ध्येयत कर्म सिद्धयम् देवसुरामनुष्येषु स्वस्वमेव जयं लभेत् एकसन्ध्या त्रिसन्ध्याय वायं पठेन्निरोधो नरः सर्वमङ्गलमाङ्गल्य भुक्तिमुक्ति च विन्दति द्रौत्रीशश्च सहस्राणि पठेच्चात्माननृणाम् कवचस्यास्य मन्त्रस्य मन्त्रसिद्धिप्रजायते अनेन मन्त्रराजेन कृतो भस्माभिमन्त्रणम् तिलकं विन्यसेद्यस्तु तस्य गृहाभयं हरेत् त्रिवारं जपमानस्तु दत्तं वायुभिमन्त्रश्च प्राशयोद्यो नरो मन्त्र नृसिंहध्यानमाचरेत् तस्य रोगप्रणश्यन्ति ये च स्युकुक्षिसम्भवा किमत्रि बहुनोक्तेन नृसिंहसदृशो भवेत् मनसा चिन्तितं यत्युस्स चोप्नोति संशयम् गर्जतं गर्जयन्तं निजभुजपटलं स्फोटयन्तं हठन्तं रूप्यतं तापयन्तं दिवि भुविदिजं क्षेपयन्तं क्षिपन्तं क्रन्दन्तं रोषयन्तं दिशि दिशि सततं संहरन्तं भरन्तं वीक्षन्तं घूर्णयन्तं शरनिकरशत्यै दिव्यं सिंहं नमामि। इति श्री ब्रह्माण्डपुराणे प्रह्लादोक्त श्री नृसिंहकवचं सम्पूर्णम्।